मदक्षुरालदम् तत्विप्रासोऽविपण्यवो जागृवाकम् सत्समिन्दते विष्णोर्यत्परमम् पदम् पर्याप्यानन्तरायाय सर्वस्थोमोतिरात्रमुत्तममहर्भवति सर्वस्याप्यै सर्वस्य दित्यै सर्वमेव तेनाप्नोति सर्वम् जयते ओम दाशरथाय विद्महे सीतावल्लभाय धीमहि रामचंद्रः प्रचोदयात् ओम जनकात्मजाय विद्महे रामपत्नी च धीमहि सीताः प्रचोदयात् ओम दाशरथाय विद्महे ऊर्मिलानाथाय धीमहि लक्ष्मणः प्रचोदयात् ओम आञ्जनेयाय विद्महे वागपुत्राय धीमहि हनुमत् प्रचोदयात् समस्त देवताभ्यो नमो नमः लोकाः समस्ताः सुखिनो भवन्तु स्वच्छ श्रीरस्तु समस्त सन्मङ्गलानि भवन्तु दिव्य सुवर्ण मंत्र पुष्पं समर्पयामि अथ हनुमत् प्रसादं यजमानस्य शिरसा गृह्णामि शतमानं भवति गतायुः पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः मरुदगेन वर्धयन्ति शतमेव गतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः इष्टकाम्यार्थप्रसिद्धिरस्तु मनोवाञ्छाप्रसिद्धिरस्तु सकल कार्यक्रमं दिग्विजयाभिवृद्धिरस्तु तथास्तु आयुष्य आयुरारोग्याभिवृद्धिरस्तु तथास्तु मनस्सङ्कल्पसिद्धिरस्तु निरन्तरं श्री अभयाञ्जनेय स्वामी एवं श्री कोदंड रामचंद्र स्वामी वरसिद्धि विनायक स्वामी परिपूर्ण दिव्यानुग्रह कृपा कटाक्ष सदा परिपूर्णता फलसिद्धिरस्तु तथास्तु ओम यो वैतां ब्रह्मणो वेदामृतेनामृतां परेण तस्मै ब्रह्मज ब्रह्माज आयुर्कीर्तिं प्रजां ददुः